येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं वयं प्रस्मः भवत्याधिकारप्रकरणस्य किञ्चित् इदानीं समाप्तिप्रायः जायमानः दृश्यते। महदेकं दीर्घं प्रकरणमासीत् यत् इतोपि एकं दीर्घप्रकरणम् अग्रे आगच्छति, शैक्षिकप्रकरणं। पर्याप्यम् अद्य किं किं सूत्रं हितः करणीयं? वृद्धाठक् अस्ति खलु? अत्र महती वृष्टिः। महाकुलात् एतत् सर्वं जातं। एतदपि जातं। वृद्धाठक् संवीरेषु बहुलम् इति सूत्रं। वृद्धात् ठक् संवीरेषु बहुलम्। वृद्धात् पदच्छेदं पश्यामः। वृद्धात् ठक् संवीरेषु स्पीकर् फोन् आफ् करोतु रे, ममैव ध्वनिः मह्यं श्रूयते। वृद्धात् ठक् संवीरेषु बहुलम् इति सूत्रम्। चतुष्पदं सूत्रं। वृद्धात् ठक् संवीरेषु बहुलम् इति चतुष्पदं सूत्रम्। तत्र किञ्चित् अनुवर्ती अस्ति। कुत्सने इति अनुवर्ती अस्ति पूर्वसूत्रात् 147 कुत्सने इति अनुवर्तते। पुनः वृद्धशब्दस्य संज्ञावाचकत्वं। वृद्धसंज्ञा अस्ति खलु। वृद्धिर्यस्य अचामादिः तद्वृद्धम् इति सूत्रं स्मरतु। यस्य शब्दस्य आदौ वृद्धिसंज्ञकवर्णः भवति तद् वृद्धसंज्ञकं भवति। तर्हि तद् वृद्धसंज्ञकमेव अत्र उल्लिखितमस्ति। वृद्धशब्दात् वृद्धसंज्ञा। वृद्धिर्यस्य अचामादिः इति वृद्धसंज्ञकात् इत्यर्थः। वृद्धादिति शारीरिकरूपेण वृद्धः अस्ति तस्मात् इति अर्थः नास्ति। अत्र वृद्धसंज्ञकः भवति। तत्रैव उक्तं। तत्र पूर्वसूत्रात् गोत्र इत्येकदेशो अनुवर्तते। अनन्तरं संवीरेषु इति प्रकृतिविशेषणं। तदा वृद्धादिति वृद्धिर्यस्य अचामादिः इति वृद्धसंज्ञकादित्यर्थः। वृद्धसंज्ञकादित्यर्थः। पुनः तावदेव भगवतस्य पश्यामः। सुवीरदेशोद्भवाः सौवीराः इति अस्ति। सुवीरदेशोद्भवाः सौवीराः सूत्रे संवीरेषु इति दृश्यते। संवीरेषु इत्यस्य आशयः तत्र किमस्ति? सुवीरगोत्रप्रत्ययान्ताः सुवीरदेशोद्भवाः इति। सूत्रस्य अर्थः सौवीरगोत्रात् गोत्रबोधक किं किमस्ति? वृद्धाद् सौवीरगोत्राद् यूनि बहुलं ठक् स्यात् कुत्सायाम् इति सूत्रार्थः। वृद्धात् सौवीरगोत्रात् यूनि। तर्हि तत्र किमस्ति? सौवीरगोत्रात् वृद्धसंज्ञकप्रातिपदिकात् युवापत्ये अर्थे युवापत्यमित्यर्थे कुत्सार्थे गम्यमाने। कुत्सार्थः गम्यमाने कुत्सायां कुत्सार्थे गम्यमाने किं भवति? विकल्पेन ठक् प्रत्ययः भवति इत्यर्थः।
तो अत्र गोत्रप्रत्ययान्तः अस्ति, अर्थात् सौवीरशब्दः दत्तः। सौवीरशब्दः दत्तः इति गोत्रार्थः अस्ति। गोत्रार्थः कथं गोत्रार्थः अस्ति इति तेन कारणेन तत्र एको गोत्रे इति नियमः। तेन कारणेन अन्ययः प्रत्ययः भवति तद् युवापत्यम् इत्यर्थे भवति इति स्वतःसिद्धम्। अर्थात् गोत्रापत्यं यदि भवति, गोत्रापत्यप्रत्ययान्तात् शब्दात् अस्ति चेत् तत्र पुनः युवापत्यम् इति तु स्पष्टम्। तेन तेन तत्र संशयः तन्नास्ति। यूनि इति ततः आयाति, अन्यथा अत्र सौवीर यूनि युवापत्यम् इति यूनि इति न दत्तमस्ति। तद् अस्माभिः तदनुवृत्तिरपि नास्ति, तद् अस्माभिः तर्कः करणीयः। कारणं गोत्रापत्यम् इति एको गोत्रे इति पुनः गोत्रार्थे पुनः अन्यप्रत्ययः तु न भवति। अत्र एको गोत्रप्रत्ययान्तः शब्दः गोत्रप्रत्ययः अस्ति सौवीरः इति। तर्हि तेन कारणेन युवापत्यम् इत्यर्थे अयं प्रत्ययः इत्युक्ते वृद्धसंज्ञक सौवीर गोत्राद्यूनि बहुलं ठक् स्यात् कुत्सायां निन्दार्थे गम्यमाने इत्यर्थः। कश्चन कः अस्ति भागवित्तिः इति कश्चन, भागवित्तिः इति कश्चन, भागवित्तिः इति कस्यचित् नाम। कस्य भागवित्तिः इति कस्यचित् नाम। भागवित्तिः इत्यस्य युवापत्यम् इत्यर्थे भाग किं भवति, भागवित्तेः भागवित्तस्य सौवीरं गोत्रापत्यं प्रथमं क्षम्यतां भगवित्तः इति मूलपदं। भगवित्तः भगवित्तः इति मूलप्रकृति भगवित्तः। सः सौवीर गोत्रोद्भूतः अस्ति, सौवीरेषु जातः, अर्थात् सुवीर कुले जातः भागवित्तः। भगवित्तस्य सौवीरं गोत्रापत्यं, भगवित्तेः कुत्सितम् अपत्यं युवा इति अस्माभिः करणीयं। तर्हि तस्य आरम्भः भगवित्तः। भगवित्तस्य सौवीरं गोत्रापत्यम् अत इञ्। तर्हि किं भवति, अत इञ् भवति चेत् भागवित्तिः इति रूपं भवति। भागवित्तिः भगवित्तस्य गोत्रापत्यमिति भागवित्तिः इति भवति। स्पष्टं? तर्हि भागवित्तिः इति पश्यतु, वृद्धसंज्ञकशब्दः अस्ति इदानीम्, अर्थात् तस्य आदिवृद्धिः अस्ति, वृद्धिवर्णः पूर्वमस्ति, अनन्तरं ततः युवापत्यं कुत्सायां किं भवति, भागवित्तेः, इदानीं भागवित्तिः इति अस्ति, भागवित्तेः कुत्सितम् अपत्यं युवा इति विग्रहः। भागवित्तेः कुत्सितम् अपत्यं युवा। इत्यर्थे किं भवति, इदानीं ठक् प्रत्ययः भवति। भागवित्ति शब्दात् ठक् प्रत्ययः, भागवित्ति शब्दात् ठक् प्रत्ययः। वदतु प्रक्रिया, भागवित्ति ठक् ककारः इत् भवति। ठक् प्रत्ययः भवति, ककारः इत्, तर्हि किं भवति, तत्र ठक् प्रत्ययस्य पुनः इकादेशः, ठस्येकः इति इकादेशः, भवति भागवित्ति इक। यस्येति च इति इकारलोपः,
भागवित्त इक भागवित्तिक इति रूपं भवति। भागवित्तिकः भागवित्तिकः इति बहुलमस्ति, तेन वैकल्पिकमस्ति। तदेव तत्र उक्तं टेक्स्ट मध्ये पश्यतु, भागवित्तेः इति भागवित्तिकः। भागवित्तेः कुत्सितं कुत्सितः भागवित्तेः कुत्सितम् अपत्यं युवा इति। भागवित्तेः भगवित्तस्य सौवीरं गोत्रापत्यं भागवित्तिः, तस्य अपत्यं युवा इत्यर्थे ठकि इकादेशे भागवित्तिक इति रूपमित्यर्थः। मनोरमां पश्यतु। भगवित्तस्य सौवीरं गोत्रापत्यं भागवित्ति, तस्यापत्यं युवा इत्यर्थे ठकि इकादेशे भागवित्तिकः इति रूपम्। पक्षे ठक् इति वैकल्पिकमस्ति। वैकल्पिकमस्ति इति कृत्वा पाक्षिकं किमस्ति? यनिञोश्च इति सूत्रेण ठक् प्रत्ययः भवति। यनिञोश्च इति सूत्रेण तत्र पश्यतु, यनिञोश्च इत्यनेन इति शेषः। यनिञोश्च यनिञोश्च इति सूत्रेण फक् प्रत्ययः भवति। फक् प्रत्ययो भूत्वा तत्र किं भवति? फक् प्रत्ययः भवति चेत् आयनादेशः। आयनादेशः भवति चेत् भागवित्ति फ भागवित्ति फक् किति च तत्र अस्ति एव। भागवित्ति आयन पुनः अकारलोपः भागवित्तायन इति रूपं भवति। भागवित्तायन। तर्हि एवं स्पष्टमस्ति, यनिञोश्च इति अनेन इति शेषः। तर्हि तत्र पश्यतु, तत्र पक्षे फक् भागवित्तायनः इति सूत्रं। पुनः टेक्स्ट मध्ये गच्छामः। तत्र पश्यतु अग्रिमं सूत्रम्। अग्रिमं सूत्रं फेश्च फेश्च च फेश्च च फेः छ च इति त्रिपदं सूत्रं। फेः छ च फेः छ च इति त्रिपदं सूत्रम्। फेः इति फिञ् प्रत्ययस्य इत्यर्थः। फेः इत्युक्ते फिञन्ताद् इत्यर्थः। संवीर इति अनुवर्तते। वृद्धाठक् संवीरेषु बहुलम् इति पूर्णम् अत्रापि अनुवर्तते। वृद्धाद् ठक् संवीरेषु बहुलम् इति अनुवर्तते। गोत्रे इति अनुवर्तते। कुत्सने इति अनुवर्तते। तस्यापत्यम् इति अनुवर्तते। तद्धिताः इति अनुवर्तते। ज्ञा प्रत्यय प्रातिपदिकं प्रत्ययः परश्च इति। तर्हि सर्वम् उक्तं मया। पुनरेकवारं पुनस्मारणाय किं किमस्ति? तस्यापत्यं तद्धिताः। एतत् सर्वत्र स्मरणीयम् अस्माभिः। एतत् सर्वम् अधिकारः अस्ति। तस्यापत्यं तद्धिताः ज्ञाप्रतिपदिकात् प्रत्ययः परश्च। एतत् तु सर्वसूत्रेषु भवति। तत्र तु एतस्य अधिकारः तु सर्वत्र अस्ति। तर्हि पुनरेकवारं स्मरणार्थम् अहम् उक्तवान् तावदेव। तर्हि सूत्रार्थं पश्यामः। छ च छ अपि छ च पूर्वं ठक् प्रत्ययः विहितः अस्ति। तेन कारणेन अत्र छ छ इति वदति। अर्थात् छ प्रत्ययः अपि भवति, ठक् च भवति कुत्सने गम्ये। कस्मात् शब्दात्? फिञन्तात्
फिञन्दाद् सौवीरगोत्राद् कश्चन सौवीरगोत्रे जातः तस्य फिञन्तत्वं कुत्र भवति गोत्रापत्यं फिञन्दाद् तत्र किं भवति तत्र सूत्रार्थं पश्यतु तत्र फिञन्दाद् सौवीरगोत्राद् अपत्ये च ठक् च कुत्सने गम्ये इत्यर्थः फिञन्द सौवीरगोत्रात् अपत्ये अर्थे कुत्सायां गम्यमाने च प्रत्ययः तदा ठक् प्रत्ययः भवति तत्र अपत्यार्थः अस्ति परन्तु विशेषार्थः कुत्सा सौवीरकुले जातः यदा कश्चन अस्ति सौवीरे कुल जातः किं तस्य नाम यमुन्दः इति तस्य नाम किमस्ति एतादृशनामानि इदानीं स्थापनीयानि यदा भवन्तः सर्वे अग्रिम जनरेशन् मध्ये कस्यचित् पुत्रः भवति चेत् तस्य यमुन्दः इत्यादि नाम स्थापयतु यमुन्दस्य यमुन्दो नाम सुवीरदेशे कश्चित् अन्यथा एतत् सर्वं लुप्तं भवति भो एतत् कः जानीयात् अग्रे गत्वा इदानीम् अस्माकमेव आश्चर्यम् एतत् एतादृशनामानि सन्ति वा नो सन्ति यमुन्दः यमुन्दो नाम सुवीरदेशे कश्चित् तस्य अपत्यं यमुन्ददेशे जातः कश्चन तर्हि तस्य अपत्यम् इत्यर्थे यमुन्दस्य अपत्यं किं भवति फिञ् प्रत्ययः भवति फिञ् प्रत्ययः भूत्वा तत्र किं भवति यामुन्दायनि इति शब्दः भवति यामुन्दायनि तस्य वस्तुतः किमस्ति अत्र पश्यतु यमुन्दस्यापत्यं यामुन्दायनि इति भवति तर्हि तस्य कारणं तत् तिकादिभ्यः इति सूत्रेण तत्र फिञ् भवति तिकादित्वात् फिञ् भवति तर्हि शब्दः भवति यामुन्दायनि इति शब्दः इदानीं तर्हि तस्य अपत्यं यामुन्दायनि इत्यस्य अपत्यं कुत्सार्थे गम्यमाने अर्थात् सः मूर्खः तृतीय यदा अर्थात् यमुन्दः यमुन्दस्य अपत्यं यामुन्दायनि तिकादिगणे अस्ति सः तिकादिगणे अस्ति चेत् फिञ् प्रत्ययः तर्हि यामुन्दायनि इदानीं फिञ्जन्त यामुन्दायनि शब्दः सौवीरगोत्र सौवीरकुल सर्वं भवति पश्यतु अत्र किं किमस्ति फिञ्जन्त शब्दः अस्ति यामुन्दायनि सौवीरगोत्रात् अस्ति अपत्य अर्थे कुत्सने गम्ये छ प्रत्ययः भवति कुत्सने गम्ये छ प्रत्ययः भवति छ प्रत्ययः भवति चेत् किं भवति छ प्रत्ययस्य ईय आदेशः अत्र वृद्धादित्यपि अस्ति तत्र पश्यतु एक विषयः अस्ति अत्र अस्तु प्रक्रियां पूर्णं कुर्मः तदनन्तरं यामुन्दायनीयः इति रूपं भवति छ प्रत्ययः भवति चेत् यामुन्दायनी छ तस्य ईय आदेशः यामुन्दायनि ईय यस्य च इति इकारलोपः यामुन्दायन ईय यामुन्दायनीय इति प्रातिपदिकम् तस्मात् सुप्रत्यये रुत्वे विसर्गे यामुन्दायनीयः यामुन्दायनीयः इति शब्दः ठक् प्रत्ययः भवति चेत् यामुन्दायनिकः इति रूपं भवति यदि ठक् प्रत्ययः भवति चेत् यामुन्दायनिकः कथं भवति यामुन्दायनि ठक्
ककारस्य संज्ञालोपः तर्हि ठस्यैकः इकादेशः यामुन्दायनि इक यामुन्दायनि इक यस्य इति चेत् इकारलोपः यस्य इति चेत् इकारलोपः यामुन्दायनिक यामुन्दायनिक इति रूपं भवति यामुन्दायनिक इति रूपं भवति प्रश्नः एषः सूत्रे सूत्रे किमस्ति फिञ् प्रत्ययः इति फे इति उक्तमस्ति फेः इति फेः इत्युक्ते प्रत्ययद्वयं भवति खलु फे इति फि इत्यस्य फे इति फि फेः इत्युक्ते फि इत्यस्य षष्ठी फेः फिञन्तात् इत्यर्थे इति एषा वदति परन्तु फिञन्त इति कथं भवति फिन् अपि प्रत्ययः अस्ति खलु फि इत्युक्ते फिञ् प्रत्ययोऽपि अस्ति फिन् प्रत्ययोऽपि अस्ति तर्हि अत्र फिञ् एव भवति इति कथं ज्ञायते इति प्रश्नः प्रत्ययद्वयमस्ति फि इति आरभ्यते अत्र फिञ् इति सूत्रे उल्लेखः नास्ति अत्र फेः इत्येव अस्ति फेः इत्युक्ते फि तस्य षष्ठी फेः इति तर्हि तथा प्रत्ययद्वयमस्ति फि आरभ्यते किं किम् एकं तु फिञ् अस्ति अपरं तु फिन् अस्ति तर्हि किमर्थम् अत्र फिञ् एव स्वीकृतः इति उच्यते इति प्रश्नः तर्हि तस्य उत्तरम् एतदस्ति अत्र सूत्रे अपरस्यापि शब्दस्य सूचनास्य अनुवृत्तिः अस्ति वृद्धशब्दस्य पश्यतु यदि फिन् प्रत्ययः फिन्नन्तः भवति तत्र वृद्धः न भवति तत् यदा यमुन्द इति शब्दः यमुन्द शब्दात् फिन् भवति चेत् यमुन्दायनि भवति यामुन्दायनि न भवति तस्य आदिवृद्धिः न भवति कारणं किमर्थं फिन् इत्यत्र ञित् अस्ति फिन् इत्यत्र नकारः अस्ति तेन आदिवृद्धिः न भवति तर्हि वृद्धत्वं न भवति तत्र वृद्धसंज्ञकत्वं न भवति यत्र वृद्धसंज्ञकत्वं भवति तत्र अयं नियमः नास्ति तद् वृद्धादिति अनुवृत्तिः अस्ति वृद्धात् ठक् संवीरेषु इति बहुलमिति अनुवृत्तिः अस्ति सो अत्र फे इति फि इति फिन्येव भवति फिन् न भवति फिन् भवति चेत् भवते वृद्धसंज्ञकरूपं न प्राप्नोति अर्थात् पहले पूर्वं दीर्घं रूपं न प्राप्नोति या इति न भवति कारणं यत्र ञित् भवति तत्र आदिवृद्धिः भवति यत्र नकारः इत् भवति तत्र तु आदिवृद्धिः न भवति तत्र तु यमुन्दायन इति रूपं भवति यमुन्दायनि तर्हि तेन ज्ञातम् अत्र फिञ् प्रत्ययः एव अस्ति फिन् प्रत्ययः नास्ति इति यत्र कुत्सितार्थः नास्ति कुत्सने किम् इति प्रश्नः यत्र कुत्सितार्थः नास्ति तत्र किं रूपं भवति तत्र यामुन्दायनि इति रूपं भवति यामुन्दायनिः यामुन्दायनि इत्येव शब्दः मूलशब्दः यामुन्दायनि शब्दात् किं भवति सामान्यतः सामान्य कुत्सने इति यदि नास्ति कुत्सने एतदर्थम् उक्तं यदि कुत्सार्थे ईदृशः शब्दः भवति यदि कुत्सार्थः नास्ति कथं रूपं भवति यामुन्दायनि तत्र अण्प्रत्ययः भवति यामुन्दायनि इति भवति तत्र अण्प्रत्ययः भवति चेदपि अण्प्रत्ययः तत्र भवति चेदपि ण्यक्षत्रिय सूत्रमस्ति खलु किं तस्य पूर्णं सूत्रं स्मरति नक्षत्रियार्षनितो यूनि लुगणिनोः इति सूत्रं किं सूत्रं नक्षत्रियार्षनितो यूनि लुगणिनोः इति एकं सूत्रमस्ति तत् सूत्रम् आगतं वा न वा न अग्रे भविष्यति अग्रे सूत्रक्रमाङ्कः दत्तः अस्ति तत्र 12 यदा 1 2 7 6 1 2 7 6 तस्य संस्कृते किं वदति पूर्णं
एकसहस्राधिक eh? एकसहस्राधिक द्विशतं 76 एकसहस्राधिक षट्सप्ततिः संस्कृतभाषायां गणना एवं न भवति। संस्कृतभाषायाम् इतः गणना भवति, रैट् तः लेफ्ट् भवति, लेफ्ट् तः रैट् न भवति। यदा वयम् 1200 इति वदति तथा नास्ति, तद् अवगच्छतु। संस्कृतभाषायां संख्यागणना इतः अस्ति, कुतः? दक्षिणतः अस्ति, वामगति, अर्थात् 6,70,200 एवं न वक्तव्यम्। 1,000 200 इत्यादिकं न वक्तव्यं। तत्सर्वं यदा इंग्लिश् अनुवादः 1273 इति, तस्य साक्षात् अनुवादः न करणीयः। संस्कृते साक्षात् भवन्तः पठितुं शक्नुवन्ति। इतः किं 6,70,200 इति वाक्यं करणीयं। तथा करणीयं। सर्वदा अङ्कानां वामतो गतिः। दक्षिणतः वाम, अङ्कानां वामतो गतिः। तर्हि अत्र ण्यक्षत्रिय आर्षञितो यूनि किं भवति? लुकाणिञोः इति सूत्रेण तत्र अण् प्रत्ययस्य लुक् लोपः भवति। तत्र तेन कारणेन तत्र लुक् लोपः भवति। लुक् लोपः भूत्वा यामुन्दायनि इत्येव भवति। इत्युक्ते यामुन्दायनेः अपत्यम् इत्यर्थे यामुन्दायने कुत्सितार्थः नास्ति। तद् दर्शयितुमेव सूत्रे कुत्सने इति शब्दः। तो कुत्सितार्थ, कुत्सः मूर्खः पुत्रः चेत् यामुन्दायनीयः अथवा यामुन्दायनिकः, उत्तमः अस्ति चेत् यामुन्दायनि इति भवति। औत्सर्गिकस्य उत्सर्गः अस्ति, तस्य अपत्यम् उत्सर्गः। औत्सर्गिकस्य इति उत्सर्गस्य उत्सर्ग अण् अस्ति, तस्य अपत्यम्। तस्य अपत्यम् इति सामान्यं सूत्रं, वयम् आदौ एव पठितवन्तः। सामान्यम् औत्सर्गिकस्य अणः ण्यक्षत्रिय इति लुक्। सूत्रे अपरं पदमस्ति सौवीर इति किम्? सौवीर इति किम्? तस्य उत्तरमस्ति तैकायनिः। तैकायनिः इति, तत्र तैकायनिः इति किमस्ति? तैकायनि इति सौवीरगोत्रे जातः नास्ति। सौवीरगोत्रे जातानामेव अयं नियमः। यश तैकायनिः तु तिकायनः, तत्र तस्य किमस्ति? तैकायनि इत्यत्र ठक् प्रत्ययः वा ठक् प्रत्ययः वा न भवति। तत्र एतादृशार्थः अपि तत्र तु तैकायनिः इत्येव रूपं भवति। तैकायनि सस्यापत्यमिति अपत्यशब्दः, तस्य अपत्यमिति औत्सर्गिक अण्, ण्यक्षत्रिय इति लुक्, तैकायनिः इत्येव रूपं भवति। अग्रिमं सूत्रम् किं सूत्रमस्ति? पठतु। फाण्डाहृति विमताभ्यां न फिञौ इति सूत्रम्। एक नाम अस्ति भो फाण्डाहृति इति। फाण्डाहृति इति कस्यचित् नाम अस्ति। फाण्डाहृति इति श्रुत्वा फैण्टम् स्मरणं भवति। फैण्टम् इति अस्ति कश्चन कार्टून् पात्रमस्ति। तर्हि फाण्डाहृति मिमताभ्यां न फिञौ इति सूत्रम्। न फिञौ इति सौवीरेषु इति अनुवर्तते। अत्रापि सौवीरगोत्रे जातः इति सौवीरेषु इति अत्रापि अनुवर्तते।
अत्र कश्चन प्रश्नः यदा अत्र यथासंख्यम् अनुदेश यथा फाण्डाहृदि शब्दात् न प्रत्ययः मिमत शब्दात् फिञ् प्रत्ययः एवं यथासंख्यम् अनुदेश समानाम् अत्र चलति वा न वा इति प्रश्नः कारण शब्दद्वयमस्ति प्रत्ययद्वयमस्ति फाण्डाहृदि इति एकः शब्दः मिमत इति अपरः शब्दः प्रत्ययमपि प्रत्ययो अपि स्तः द्वौ न इत्यपि अस्ति फिञ् इत्यपि अस्ति अत्र काचित् चर्चा अस्ति अर्थ एषा चर्चा अस्ति तत्र यथासंख्यः समानम् इति सूत्रं तु न चलति इति केषाञ्चन मतं किमर्थं न चलति किमर्थं न भवति इत्युक्ते आचार्यः समासनियमान् उल्लङ्घितवान् अस्ति अत्र पश्यतु फण्डाहृदि ममदाभ्याम् इत्यत्र समासनियमः नास्ति समासनियमे परिवर्तनं कृतवान् आचार्यः द्वन्द्वसमासस्य नियमः कः अस्ति द्वन्द्वसमासस्य नियमः अस्ति अल्पास्तरः इति यत्र अल्पाः स्वराः भवन्ति तस्य वर्णस्य प्रयोग तस्य पदस्य प्रयोगः पूर्वनिपातः भवति तस्य यदा शिवपार्वती इत्यादि यत्र अल्पस्वराः भवन्ति तस्य प्रथमं करणीयं तदनन्तरं द्वितीयं करणीयम् अल्पास्तरमिति तत्र सूत्रमस्ति नियमः एवमस्ति तेन कारणेन पार्वती शिवः इति रूपं न भवति शिवपार्वती इति भवति शिवकेशवौ इति भवति केशवशिवौ इति न भवति कोऽपि वदति अरे अहं विष्णुभक्तः केशवस्य भक्तः तर्हि तस्य नाम प्रथमं भवतु शिवस्य द्वितीयं भवतु इति न चलति भवतः अभिमानं मनसि भवतु व्याकरणे न चलति व्याकरणे तु शिवकेशवौ एव भवति तर्हि अत्र आचार्यः किञ्चित् विपरीतं कृतवान् अस्ति पश्यतु फाण्डाहृदिश्च मिमतश्च फाण्डाहृद मिमिति इति शब्दः फाण्डाहृदिः मिमतः फाण्डाहृद मिमतौ ताभ्यां फाण्डाहृद मिमताभ्याम् इति अस्ति तर्हि मिमत इति अल्पाच् फाण्डाहृदि इति अधिकाच् परन्तु तस्य शब्दस्य प्रयोगः आचार्यः पूर्वं कृतवान् तेन कारणेन आचार्यस्य मनसि तत्र किं नास्ति इति यथासंख्यं भवतु इति नास्ति इति केचन वदन्ति पश्यतु तदेव न इह यथासंख्यम् अत्र यथासंख्यनियमं न अनुवर्तते यथासंख्यनियमम् इत्युक्ते क्रमशः प्रथमस्य स्थानिनः प्रथमः आदेशः द्वितीयस्य स्थानिनः द्वितीयः आदेशः इति यथासंख्यम् इत्युक्ते फाण्डाहृदि से न प्रत्ययः मिमत शब्द से फिञ् प्रत्ययः इति वस्तुतः यथासंख्य नियमः परन्तु सः नियमः अत्र न भवति किमर्थम् अल्पास्तरस्य परनिपातात् लिङ्गात् अल्पास्तरस्य आचार्यः किं कृतवान् परनिपातं कृतवान् वस्तुतः पूर्वनिपातः करणीयः अल्पास्तरस्य पूर्वनिपातः करणीयः अर्थात् एतत् मिमत शब्दः वस्तुतः मिमत फण्डाहृदिभ्याम् इति करणीयम् समासः तथा भवेत् मिमत फाण्डाहृदिभ्याम् इति करणीयम् समासनियमानुसारं परन्तु आचार्यः विपरीतं कृतवान् तेन लिङ्गात् तस्मात् सूचनात् किं भवति किं ज्ञातव्यम् अत्र यथासंख्यनियमः नास्ति इत्युक्ते फण्डाहृदि शब्दात् फिञ् अपि भवति मिमत शब्दात् नापि भवितुमर्हति यथासंख्य